ईश्वरः परमा कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् चिन्तामणि प्रकरसत्मशुकल्पवृक्ष लक्षावुतेषु सुरभिरभिपालयन्तम् लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि वेणुं क्वनन्तम् अरविन्ददलायताक्षं बर्हावतं समसिताम्बुधसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादि अनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं भजामि पन्तास्तु कोटिशतवत्सरसम्प्रगम्यो वायुरतापि मनसो मुनिपुङ्गवानां सोऽप्यसति यत्प्रपदसिम्य विचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दन्ताः अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभाविता धीयो मनुजस्तथैव सम्प्राप्य रूपा महिमा सनयानभूषाः सुप्तैर्यमेव निगमा प्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिः काव्य एव निजरूपतय कलाभिः गोलोक एव निवसत्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनचुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरम् अचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन दिष्टं नानावतारम् अकरोत् भुवनेषु किन्तु कृष्णः स्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिस्वशेषवसुधातिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि मायायि यस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषयभेदवितायमाना सत्त्वावलम्बि परसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मय रसात्पतय मनसु यत् प्राणिनां प्रतिपलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजिताम्नि तले ततस्य देवी महेश हरिधाम सुतेषु तेषु ते ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलय साधन शक्तिरेका चायेव यस्य भुवनानि विवर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधि विकारविशेषयोगा सञ्जायते न हि ततः पृथगस्ति हेतोः यशम्भूतामपि ततः समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाचर्येव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्म यस्तादृक् एव हि च विष्णुतय विभाति गोविन्दमादिपुरुषं तमहं भजामि यत्कारणान्नवाचले भजति स्म योगा निद्रामनन्तजगदण्डसरोमकूपाः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि
यस्यैकनिःश्वसितकालमतावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथाः विष्णुर्महान्तः यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान्यथा स्म सकलेषु निदेषु तेजाः स्वीयं कियत् प्रकटयति अभितद्वतत्र ब्रह्माय येष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगां विनिधाय कुम्भा द्वन्द्वे प्रणामसमये स गणाधिराजाः विघ्नं निहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमारुद्दिशाश्च कालास्ततात्मा मनसिति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेष तेजाः यस् अग्नया भ्रमति संवृता कालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोत्पापनिशय श्रुतय तपांसि ब्रह्मादिकीटपटगावध्यायाश्च जीवाः यद्दत्तमात्रविभव प्रकटप्रभाव गोविन्दमादिपुरुषं तमहं भजामि यस्विन्द्रगोपं मतवेन्द्रमहोस्वकर्म बन्धानुरूपबलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजा गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजा प्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावै सञ्चिद्य तस्य सदृशीं तनुमपुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्ताकान्तः परमपुरुषकल्पतरुः दुर्भावोमिश्चिन्तामणिगणमयी तोयमभृतम् कथागानं नाट्यं गमनम् अपि वंशी प्रियसखी चिदानन्दं ज्योतिपरमपि तद्दस्वाद्यमपि च स यत्र क्षीराब्धि सरवती सुरभीयश्च सुमहान् निमिषार्धाख्यो वा व्रजति न हि यत्रापि समया भजेष्वेतद्वीपं तमहं ह्यकूरोपमिति यम् विदन्तस्ते सन्ताः क्षितिविरलचाराः कतिपये